पंचमोऽध्यायः। अस्य उत्तमचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः ब्राह्मरी बीजम् सूर्यस्तत्वम् सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थम् कामार्थे जपे विनियोगः ध्यानम् घंटाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् घंटाशूलहलानि घंटाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् हस्ताब्जैर्दधतीम् घनान्तविलसच्छीतांशुतुल्यप्रभाम् घंटाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् घंटाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् घंटाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतांशुतुल्यप्रभाम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतांशुतुल्यप्रभाम् गौरीदेहसमुद्भवां त्रिजगताम् आधारभूताम् महापूर्वामत्र सरस्वतीम् अनुभजे शुम्भादिदैत्यार्दिनीम् गौरीदेहसमुद्भवां त्रिजगताम् आधारभूताम् महापूर्वामत्र सरस्वतीम् अनुभजे शुम्भादिदैत्यार्दिनीम्
ॐ क्लीं ऋषिरुवाच ॐ क्लीं ऋषिरुवाच ॐ क्लीं ऋषिरुवाच If you note here, the third akshara from Navakshari will be used here because it is the third Adhyaya Devata, which is Mahasaraswati. Pura Shumbhanishubhabhyam पुरा शुम्भनिशुम्भाभ्यां पुरा शुम्भनिशुम्भाभ्याम् Asurabhyam Sachipatehe असुराभ्यां सचीपतेः Trailokyam Yajnabhagascha त्रैलोक्यं यज्ञभागाश्च Krita Madabalashrayat हृता मदबलाश्रयात् Pura Shumbhanishubhabhyam Asurabhyam Sachipatehe पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपतेः पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपतेः Trailokyam Yajnabhagascha त्रैलोक्यं यज्ञभागाश्च Krita Madabalashrayat हृता मदबलाश्रयात् Taveva Suryatam Tadvad तावेव सूर्यतां तद्वत् Adhikaram Tataindavam अधिकारं तथैन्दवम् Davam आ, Tataindavam अधिकारं तथैन्दवम् Kaubheramatayam Yancha कौबेरमथयाम्यं च Chakrate Varunasya cha चक्राते वरुणस्य च Taveva Pavanardhincha तावेव पवनर्धिं च Chakrathurvannikarma cha चक्रतुर्वह्नि कर्म च Tato Deva Vinirduta ततो देवा विनिर्धूता Prashtarajyah Parajitaah भ्रष्टराज्याः पराजिताः Kritadikaras Tridashas कृताधिकारास्त्रिदशास् ताभ्यां सर्वे निराकृताः ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् संस्मरन्त्यपराजिताम् तयास्माकं वरो दत्तो तयास्माकं वरो दत्तो यथापत्सु स्मृता किलाः यथा पत्सु स्मृताखिलाः महा भवतां भवतां नाशयिष्यामि नाशयिष्यामि तत्क्षणात् परमापदः तत्क्षणात् परमापदः इति कृत्वा मतिं देवा इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् हिमवन्तं नगेश्वरम्
हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः विष्णुमायां प्रतुष्टुवुः देवावूचुः देवाऊचुः नमो देव्यै महादेव्यै नमो देव्यै महादेव्यै शिवायै सततं नमः शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् नियताः प्रणताः स्मताम् रौद्रायै नमो नित्यायै रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः सुखायै सततं नमः कल्याण्यै प्रणतामृद्ध्यै कल्याण्यै प्रणतामृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः सिद्ध्यै कूर्म्यै नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै नैऋत्यै भूभृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै दुर्गायै सारायै सर्वकारिण्यै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु you can go ahead just once या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु विष्णुमाये या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः
या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी Thank you. 50 shlokas are over. Next Yes. person. I can go next. Yeah, please go ahead. I think you covered up with Shraddha. Shanti. That is done. Yeah. या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता Me नमस्तस्यै is नमो। dirgham. So ya devi sarvabhuteshu lakshmi rupena samstita. या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः। Indriyanam adhishtatri. इन्द्रियाणाम् अधिष्ठात्री इन्द्रियाणाम् अधिष्ठात्री Bhutanam chakileshu ya. भूतानां चाखिलेषु या भूतानां चाखिलेषु या Indriyanam adhishtatri. Bhutanam chakileshu ya. इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या Bhuteshu satatam tasyai. भूतेषु सततं तस्यै भूतेषु सततं तस्यै Vyaptyai devyai namo namaha. व्याप Okay, this book says Vyapti Devyai. No, So is it Vyaptyai devyai. I think in our book it's Vyaptyai devyai, right? Yeah, I'm holding the text. Vyapyas. Okay, so it should be Vyaptyai Devyai Namo Namaha. Huh? Is it Vyaptyai in our book? I have this our text, Sanskrit text with me, the big one. What does it say? It says Vyapti dash Devyai Namo Namaha. Okay, then have it as Vyapti devyai namo namaha. Okay. Bhuteshu satatam tasyai Vyapti Devyai Namo Namaha. Bhuteshu satatam tasyai Vyapti Devyai Namo Namaha. Sorry, இது Vyapti தான் இருக்கு. I'm sorry, Okay. I saw. Yeah, Vyapti. Sanskrit la. Okay. Number book. Okay. Vyapti devyai namo namaha. इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। Chitirupena ya kritsnam. चितिरूपेण या कृत्स्नम् चितिरूपेण या कृत्स्नम् Etad vyapyastita jagat. एतद्व्याप्य स्थिता जगत् एतद्व्याप्य स्थिता जगत् 2 more times. एतद्व्याप्य स्थिता जगत् एतद्व्याप्य स्थिता जगत् चितिरूपेण या कृत्स्न चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् चितिरूपेण या कृत्स्न चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत्
चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै नमो नमः. नमस्तस्यै नमो नमः नमस्तस्यै नमो नमः Okay, we'll go to the next one. Stutasurair पूर्वमभीष्टसंश्रयात्. स्तुतासुरै so this should be for स्तुतासुरै पूर्वम् अभीष्टसंश्रयात्. स्तुतासुरैः पूर्वमभीष्टसंश्रयात्. स्तुतासुरैः पूर्वमभीष्टसंश्रयात् स्तुतासुरैः पूर्वमभीष्टसंश्रयात् स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता. तथा सुरेन्द्रेण दिनेषु सेविता तथा सुरेन्द्रेण दिनेषु सेविता तथा सुरेन्द्रेण दिनेषु सेविता स्तुतासुरैः पूर्वमभीष्टसंश्रयात्. स्तुतासुरैः पूर्वमभीष्टसंश्रयात् स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता. तथा सुरेन्द्रेण दिनेषु सेविता तथा सुरेन्द्रेण दिनेषु सेविता करोतु सान्नः शुभहेतुरीश्वरी. करोतु सान्नः शुभहेतुरीश्वरी करोतु सान्नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः. शुभानि भद्राण्यभिहन्तु चापदः शुभानि भद्राण्यभिहन्तु चापदः यभिहन्तु चा भद्राण्यभिहन्तु चापदः. शुभानि भद्राण्यभिहन्तु चापदः यभि शुभा YABI यभिहन्तु च भद्राण्यभिहन्तु चापदः. शुभानि भद्राण्यभिहन्तु चापदः शुभानि भद्राण्यभिहन्तु चापदः शुभानि भद्राण्यभिहन्तु चापदः करोतु सान्नः शुभहेतुरीश्वरी. शुभानि भद्राण्यभिहन्तु चापदः. करोतु सान्नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः करोतु सान्नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोद्धतदैत्यतापितैर्. या साम्प्रतं चोद्धतदैत्यतापितैर् या साम्प्रतं चोद्धतदैत्यतापितैर् या साम्प्रतं चोद्धतदैत्यतापितैर् अस्माभिरीशा च सुरैर्नमस्यते. अस्माभिरीशा च सुरैर्नमस्यते अस्माभिरीशा च सुरैर्नमस्यते या साम्प्रतं चोद्धतदैत्यतापितैर्. अस्माभिरीशा च सुरैर्नमस्यते. या साम्प्रतं चोद्धतदैत्यतापितैर् अस्माभिरीशा च सुरैर्नमस्यते या साम्प्रतं चोद्धतदैत्यतापितैर् अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः. या च स्मृता तत्क्षणमेव हन्ति नः या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः. सर्वापदो भक्तिविनम्रमूर्तिभिः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच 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 एवं स्तवाभियुक्तानां देवानां तत्र पार्वती.
एवं स्तवाभियुक्तानां देवानां तत्र पार्वती एवं स्तवाभियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौ तो ये जाह्नव्यान्नृपनन्दन स्नातुमभ्याययौ ये जाह्नव्या नृपनन्दन स्नातुमभ्याययौ ये जाह्नव्या नृपनन्दन स्नातुमभ्याययौ ये जाह्नव्या नृपनन्दन साब्रवीतान् सुरान् साब्रवीतान् सुरान् सुभ्रूर् साब्रवीतान् सुरान् सुभ्रूर् साब्रवीतान् सुरान् सुभ्रूर् भवद्भिस्तूयतेऽत्र का भवद्भिः स्तूयतेऽत्र का भवद्भिः स्तूयतेऽत्र का भवद्भिः भवद्भिः is there, right? So you can join together. Bhavadbhistuyatethra bhavadbhistuyatethra ka, like that. भवद्भिः स्तूयतेऽत्र का भवद्भिः स्तूयतेऽत्र का भवद्भिः स्तूयतेऽत्र का साब्रवीतान् सुरान् सुभ्रूर्भवद्भिस्तूयतेऽत्र का साब्रवीतान् सुरान् सुभ्रूर्भवद्भिस्तूयतेऽत्र का साब्रवीतान् सुरान् सुभ्रूर्भवद्भिस्तूयतेऽत्र का साब्रवीतान् सुरान् सुभ्रूर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्य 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 समुद्भूताब्रवीचिवा समुद्भूता ब्रवीच्छिवा समुद्भूता ब्रवीच्छिवा शरीरकोशतश्चास्य समुद्भूताब्रवीचिवा शरीरकोशतश्चास्य समुद्भूता ब्रवीच्छिवा शरीरकोशतश्चास्य समुद्भूता ब्रवीच्छिवा स्तोत्रं ममैतत्क्रियते स्तोत्रं ममैतत्क्रियते स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः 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 स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे देवैः समेतैः समरे देवैः समेतैः समरे देवैः समेतैः समरे निशुम्भेन पराजितैः निशुम्भेन पराजितैः निशुम्भेन पराजितैः देवैः समेतैः समरे निशुम्भेन पराजितैः देवैः समेतैः समरे निशुम्भेन पराजितैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्य शरीरकोशाद्यत्तस्य पार्वत्या निःसृताम्बिका पार्वत्या निःसृताम्बिका पार्वत्या निःसृताम्बिका शरीरकोशाद्यत्तस्य पार्वत्या निःसृताम्बिका शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु कौशिकीति कौशिकीति समस्तेषु कौशिकीति समस्तेषु ततो लोकेषु गीयते
ततो लोकेषु गीयते, ततो लोकेषु गीयते. Is it a small she in your book? Kaushikiti samaste. Is that like that? Yes, yes, Guruji. Okay. Kaushikiti samasteshu tato lokeshu ghiyate. कौशिकीति समस्तेषु ततो लोकेषु गीयते, कौशिकीति समस्तेषु ततो लोकेषु गीयते. तस्यां विनिर्गतायां तु तस्यां विनिर्गतायां तु, तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कृष्णा भूत्सापि पार्वती, कृष्णा भूत्सापि पार्वती. कालिकेति समाख्याता कालिकेति समाख्याता, कालिकेति समाख्याता. हिमाचलकृताश्रया. हिमाचलकृताश्रया, हिमाचलकृताश्रया. Repeat the last two lines. तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया. तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती, कालिकेति समाख्याता हिमाचलकृताश्रया. तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती, कालिकेति समाख्याता हिमाचलकृताश्रया. ततोऽम्बिकां परं रूपं ततोऽम्बिकां परं रूपं, ततोऽम्बिकां परं रूपं. बिभ्राणां सुमनोहरम् बिभ्राणां सुमनोहरं, बिभ्राणां सुमनोहरं, बिभ्राणां सुमनोहरं. ददर्श चण्डो मुण्डश्च ददर्श चण्डो मुण्डश्च, ददर्श चण्डो मुण्डश्च. भृत्यो शुम्भनिशुम्भयोः भृत्यौ शुम्भनिशुम्भयोः, भृत्यौ शुम्भनिशुम्भयोः. ताभ्यां शुम्भाय चाख्याता. ताभ्यां शुम्भाय चाख्याताम्. Is there a bindu on tam? No. Is it there in your book? Oh, no, it's not. I'm sorry. ताभ्यां शुम्भाय चाख्याता, ताभ्यां शुम्भाय चाख्याता. साती वसुमनोहरा. साती वसुमनोहरा, साती वसुमनोहरा. ताभ्यां शुम्भाय चाख्याता साती वसुमनोहरा. ताभ्यां शुम्भाय चाख्याता, साती वसुमनोहरा. ताभ्यां शुम्भाय चाख्याता, साती वसुमनोहरा. काप्यास्ते स्त्रीमहाराज वासयन्ती हिमाचलम्. काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम्. काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम्. Once more. काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम्. काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम्. ताभ्यां शुम्भाय चाख्याता साती वसुमनोहरा. काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम्. ताभ्यां शुम्भाय चाख्याता साती वसुमनोहरा. काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम्. Thank you, Sujata ji. नैव तादृक्वचिद्रूपम् नैव नैव तादृक्वचिद्रूपं, नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमम्. दृष्टं केनचिदुत्तमं, दृष्टं केनचिदुत्तमम्. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमम्. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमम्. नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमम्. ज्ञायतां काप्यसौ देवी गृह्यतां सा सुरेश्वर. ज्ञायतां काप्यसौ देवी गृह्यतां च सुरेश्वर. ज्ञायतां काप्यसौ देवी गृह्यतां च सुरेश्वर. स्त्रीरत्नमति चार्वङ्गी
द्योतयन्ती दिशत्विषा स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्पृशा स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्पृशा ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्पृशा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्ति ते गृहे त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्ति ते गृहे भान्ति ते गृहे राइट sorry bhanti te grihe yeah त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावत समानीतो गजरत्नं पुरन्दरात् ऐरावतः समानीतो गजरत्नं पुरन्दरात् ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्छैश्रवाहयः पारिजाततरुश्चायं तथैवोच्छैश्रवाहयः पारिजाततरुश्चायं तथैवोच्छैश्रवाहयः विमानं हंससंयुक्त मेतत्तिष्ठति तेऽङ्घणे विमानं हंस संयुक्त मेतत्तिष्ठति तेऽङ्गणे विमानं हंस संयुक्त मेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीत् वेदसोद्भुतम् रत्नभूतमिहानीतं यदासीद् वेदसोद्भुतं रत्नभूतमिहानीतं यदासीद् वेदसोद्भुतम् निधिरेष महापद्मः समानीतो धनेश्वरात् निधिरेष महापद्म समानीतो धनेश्वरात् निधिरेष महापद्म समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजाम् छत्रन्ते वारुणङ्गेः काञ्चनस्रावितिष्ठति छत्रं ते वारुणं गेहे काञ्चनस् what is that छत्रन्ते वारुणङ्गेः काञ्चनस्रावितिष्ठति okay stra it is okay छत्रं ते वारुणं गेहे काञ्चनस्त्रावितिष्ठति छत्रं ते वारुणं गेहे काञ्चनस्त्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिधा नाम शक्तिरीशत्वया हृता मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वया हृता मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वया हृता पाशः सलिलराजस्य भातुस्तव परिगृहे पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः निशुम्भस्याब्धिजाताश्च समस्ता रत्नजायतः
निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः। Once more. निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः। वह्निरपि दधौ तुभ्यम् अग्निशौचे च वाससि। वह्निरपि दधौ तुभ्यम् अग्निशोचे च वाससि। शौचे वह्निरपि अग्निशौचे च शौचे यस् वह्निरपि दधौ तुभ्यम् अग्निशौचे च वाससि। वह्निरपि दधौ तुभ्यम् अग्निशौचे च वाससि। Once more. वह्निरपि दधौ तुभ्यम् अग्निशौचे च वाससि। वह्निरपि दधौ तुभ्यम् अग्निशौचे च वाससि। एवं दैत्येन्द्ररत्नानि समस्तान्याकृतानि ते। एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते। एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते। स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच ऋषिरुवाच निशम्येति वचः शुम्भः सतदा चण्डमुण्डयोः। निशम्येति वचः शुम्भः सतदा चण्डमुण्डयोः। निशम्येति वचः शुम्भः सतदा चण्डमुण्डयोः। प्रेषयामास सुग्रीवं दूतं देव्या महासुरम्। प्रेषयामास सुग्रीवं दूतं देव्या महासुरम्। प्रेषयामास सुग्रीवं दूतं देव्या महासुरम्। इति चेति च वक्तव्या सा गत्वा वचनान् मम। इति चेति च वक्तव्या सा गत्वा वचनान् मम। इति चेति च वक्तव्या सा गत्वा वचनान् मम। यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु। यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु। यथा चाप्येति सम्प्रीत्या तथा कार्यं त्वया लघु। स तत्र गत्वा यत्रास्ते शैलो चलो। स तत्र गत्वा यत्रास्ते शैलो देशेति शोभने। शैलोद्देशेति शोभने। शैलोद्देशेति शोभने। स तत्र गत्वा यत्रास्ते शैलो देशेति शोभने। स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने। स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने। तां च देवीं ततः प्राहः लक्षणं मधुरया गिरा। तां च देवीं ततः प्राह श्लक्षणं मधुरया गिरा। तां च देवीं ततः प्राह श्लक्षणं मधुरया गिरा। दूत उवाच दूत उवाच one point in the previous word, some people say it as prahash lakshanam. Whatever is easy for you, you pronounced it correctly, but for others I'm just saying, if it is difficult, you can also pronounce it as tam cha devim tatav prahash. The sh can go along with the h of praha. Prahash lakshanam maduraya ghira, if that is easier. Whatever is convenient for you. Devi Question. Devi. Sorry, is that Lakshnam or Lakshanam? Because here it shows Ksha is Lakshanam. half. Yeah, Lakshnam. Prahash Lakshnam Maduraya Gira Lakshnam. Okay. Got it. Devi Daityeshwara Shumbas Trailokye Parameshwaraha. देवी दैत्येश्वर शुंभस्त्रैलोक्ये परमेश्वरः। देवी दैत्येश्वर शुंभस्त्रैलोक्ये परमेश्वरः। दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहा गतः। दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः। दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः। अव्याहताज्ञसर्वासु यः सदा देवयोनिषु। अव्याहताज्ञसर्वासु यः सदा देवयोनिषु।
अव्याहताग्न सर्वासु यः सदा देवयोनिषु निर्जिता किल दैत्यारि स यदाह शृणुष्व तत् निर्जिता किल दैत्यारि स यदा शृणुष्व तत् निर्जिता किल दैत्यारि स यदाह शृणुष्व तत् निर्जिता किल दैत्यारि स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः मम त्रैलोक्यमखिलं मम देवावशानुगाः मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वान् उपाश्नामि पृथक् पृथक् यज्ञभागानहं सर्वान् उपासनामि पृथक् पृथक् उपाश्नामि यज्ञभागा उपाश्नामि पृथक् पृथक् ओके यज्ञभागानहं सर्वान् उपाश्नामि पृथक् पृथक् यज्ञभागानहं सर्वान् उपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः शेषतः त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृतं देवेन्द्रवाहनम् तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनम् क्षीरोदमतनोद्भूतम् अश्वरत्नं ममामरैः क्षीरोदमथनोद्भूतम् अश्वरत्नं ममामरैः क्षीरोदमथनोद्भूतम् अश्वरत्नं ममामरैः उच्चैश्रवसंज्ञं तत् प्रणिपत्य समर्पितम् उच्चैः इंग we should I You have to pronounce the Uchchaishravas. visarga Rama, it's a horse. Uchchaishravas. So yeah. Uchchaishravasasangam tat pranipatya samarpitam. उच्चैश्रवसंयज्ञ संयं तत् प्रणिपत्य समर्पितम् उच्चैश्रवसंयं तत् प्रणिपत्य समर्पितम् उच्चैश्रवसंयं तत् प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने रत्नभूतानि भूतानि तानि मय्येव शोभने रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवि लोके मन्यामहे वयम् स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयम् स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयम् सा त्वमस्मान् उपागच्छ यतो रत्नभुजो वयम् सा त्वमस्मान् नृपागच्छ यतो रत्नभुजो वयम् सा त्वमस्मान् नृपागच्छ यतो रत्नभुजो वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमुरविक्रमम् मां वा ममानुजं वापि निशुम्भमुरुविक्रमम् मां वा ममानुजं वापि निशुम्भमुरुविक्रमम् मां वा ममानुजं वापि निशुम्भमुरुविक्रमम् भज त्वं चञ्चलापाङ्गि रत्नभूतासि वैयतः भज त्वं चञ्चलापाङ्गि रत्नभूतासि वैयतः भज त्वं चञ्चलापाङ्गि रत्नभूतासि वैयतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज एतद्बुद्ध्या समालोच्य
मत्परिग्रहतां प्रज एतद् बुद्ध्या समालोच्य मत्परिग्रहतां प्रज ऋषिरुवाच ऋषिरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् दुर्गा भगवती भद्रा ययेदं धार्यते जगत् दुर्गा भगवती भद्रा ययेदं धार्यते जगत् देव्युवाच देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः त्रैलोक्याधिपतिः शम्भो निशुम्भश्चापि शुम्भो शुम्भो शु- त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथम् किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथम् किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथम् श्रूयताम् अल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति यो मे प्रतिबलो लोके समे भर्ता भविष्यति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु मां चित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु मां चित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूतोवाच दूत उवाच अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रतः अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रतः अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठे अग्रे शुम्भनिशुम्भयोः इट्स दग्रे हियर दग्रे ताने अग्रे after तिष्ठेत् प्लस अग्रे becomes तिष्ठेद् oh अग्रे they have not okay they have put tishte space dagre so I okay त्रैलोक्ये अग्रेन् मातिकोङ्गो तिष्ठेत् अग्रेन् मातिकोङ्गो okay तिष्ठेत् अग्रे okay त्रैलोक्ये पुमांस् तिष्ठेत् पुमांस् okay तिष्ठेत् त्रैलोक्ये तिष्ठेत् तिष्ठेत् okay अग्रे शुम्भनिशुम्भयोः त्रैलोक्ये कः पुमांस्तिष्ठेत् अग्रे शुम्भनिशुम्भयोः त्रैलोक्ये कः पुमांस्तिष्ठेत् अग्रे शुम्भनिशुम्भयोः त्रैलोक्ये कः पुमांस्तिष्ठेत् अग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि अन्येषामपि दैत्यानां सर्वे देवा न वै युधि अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तस्तुर्येषान्न संयुगे इन्द्राध्या सकला देवास्तस्तुर्येषां न संयुगे
इन्द्राद्याः सकला देवास्तस्तुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखम् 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 सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूत गौरवामागमिष्यसि केशाकर्षणनिर्धूत गौरवामागमिष्यसि केशाकर्षणनिर्धूत गौरवामागमिष्यसि देव्युवाच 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 एवमेतद्बली शुम्भो निशुम्भश्चापि तादृशः एवमेतद्बली शुम्भो निशुम्भश्चापि तादृशः एवमेतद्बली शुम्भो निशुम्भश्चापि तादृशः किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः सत्वं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः सत्वं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत् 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 ॐ श्रीजगदम्बार्पणमस्तु ॐ श्री जगदम्बार्पणमस्तु Thank you. This completes the 5th chapter. थैंक यू गुरुजी Thank you, Guruji. Namaskar.